ॐ अथ श्रीगणेशदिव्यदुर्गस्तोत्रम्। श्रीकृष्ण उवाच। वद शिव महानाथ पार्वतीरमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणु कृष्ण प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् गणेशदुर्गदिव्यञ्च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं किमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सलः। ईश्वर उवाच। शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभम्। संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेय्यामग्नितेजसा यां यां लम्बोदरो रक्ष्येत् नैऋत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदप्रभुः। गणेशः पातु औदीच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेद्धूम्रवर्णो ह्यधस्तात् पापनाशनः। एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्मकृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागमसहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्ततुण्डस्य नरो भुङ्क्ते तु भक्तितः। राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। शाकिनी डाकिनी भूतप्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गहेरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। इति श्रीपद्मपुराणे गणेशदिव्यदुर्गस्तोत्रं सम्पूर्णम्।